शुक्लां वरदहं विष्णुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्तस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विश्वेश्वरं साम्बवोऽर्जुं प्रणिपत्यगिरां गुरुं टीकां सुचरितां कुरुवे तर्कसङ्ग्रहदीपितां वन्दे गुरुं शुभं साम्बं दक्षिणामूर्तिमभुजं यद्वन्दनेन बन्धोऽभिविन्देत् पुंसमानताम्। एतावता पदविशेषजन्य पदार्थोपस्थितिरेव शाब्दबोधं प्रति कारणम् इत्येतावत्पर्यन्तम् आगतम्। इदानीं योगशक्तिः नाम योगः रूढिः इति तत्र पदानां तत्र प्रभेदाः सन्ति। तत्र यौगिकं रूढं योगरूढं यौगिकरूढम् इति पदं चतुर्विधं भवति। यौगिकं रूढं योगरूढं यौगिकरूढं च। तत्र रूढिः नाम का इत्युक्तौ प्रथमतया योगः नाम कः इत्युक्तौ अवयवशक्तिः योगः इत्युच्यते। अवयवशक्तिः इत्यस्य कः अर्थः इत्युक्तौ यत्र अस्माभिः इदं व्युत्पत्त्यादिकम् उच्यते खलु, नाम अस्य शब्दस्य कथम् उत्पत्तिः नाम रूपं कथं सिद्धम् अथवा तस्य मूलं किं, तत्र केन धातुना इदं रूपं निष्पन्नं। पंकजं पंकजशब्दः कदाचित् पंकात् जायते इति पंकजम् इत्येवं रूपेण उच्यते खलु। तर्हि पंकात् यद्यदुत्पन्नं तत्सर्वमपि पंकजं भवितुमर्हति इत्येवं रूपेण किञ्चिदेव व्याख्यानानि तत्र तत्र दृश्यन्ते। तर्हि इदं यत् अवयवः, अवयवः नाम पदानां ये अवयवाः प्रकृतिप्रत्ययात्मकाः। प्रकृतिप्रत्ययात्मकाः नाम धातुः तदुत्तरं कः प्रत्ययः इत्येवं रूपेण तत्र यत्र तावत् किं तादृश पदगत अवयवेभ्यः कश्चन अर्थः ज्ञायते, तस्मिन् अर्थे च तस्य शब्दस्य शक्तिः स्वीक्रियते। तत्पदं यदस्ति तत् यौगिकं भवति, योगरूप शक्तिविशिष्टं भवति, यौगिकं भवति। यत्र तु एतादृश अवयवशक्तिः भवति सर्वेषां पदानां क्वचित् धातुनिष्पन्नत्वमेव संस्कृतभाषायाम् अस्ति। इदम् अत्र विशेषः, अयं विशेषः। तथापि बहूनां शब्दानां घटः इत्यस्ति अथवा गौः इत्यस्ति, तेषां यदा प्रयोगः मया क्रियते तत्र कः तत्र अवयवः नाम ते कथं तस्य निष्पत्तिः रूपस्य इति अस्माकं तावत्पर्यन्तं किं बुद्धिर्न गच्छति, किन्तु उपस्थितिस्तु भवति, पदार्थस्य उपस्थितिस्तु भवति। गौः इत्युच्यते चेत् गौः गोः तत्र बोधः भवति। किमर्थं तथा प्रसिद्धमस्ति? तत्र समुदायशक्तिः इत्युच्यते, नाम तत्र उपस्थितिलाघवं। शीघ्रं कश्चन पदार्थः नियतरूपेण एकस्य शब्दस्य प्रयोगे नियतरूपेण शीघ्रं यः पदार्थः उपस्थितः भवति तस्मिन् पदार्थे तस्य पदस्य रूढिशक्तिरस्ति इत्यङ्गीक्रियते। रूढिः, रूढम् इत्यपि अस्माकं प्रान्तीयभाषास्वपि रूढशब्दः, रूढि रूढ इति शब्दद्वयमपि किञ्चित् एतादृश सम अर्थे, एतत् सम अर्थे एव प्रयुज्यते। तर्हि रूढं नाम किम्? इदानीं गौः इति मया प्रयुक्तं। गौः इति यदा प्रयुज्यते तदा अस्य प्रकृतिः का, प्रत्ययः किं, केन धातुना इदम् अयं शब्दः उत्पन्नः इत्यादिकं किमपि अस्माकं न स्फुरति। गौः इत्युक्तौ गौः, कुड्यं, घटः, एवं रूपेण यद्यत् बहूनां शब्दानां प्रायः अस्माकं रूढिशक्तिः एव अवगमः भवति, केषाञ्चित् शब्दानां यौगिकरीत्या भवति। एतदतिरिच्य यौगिकरूढं योगरूढम् इत्यपि, योगरूढं यौगिकरूढम् इत्यपि तत्र शब्दानां चातुर्विध्यमस्ति। तत्र आदौ पंकजादिपदेषु योगरूढिः। इदानीं पंकजशब्दः अस्ति। पंकजशब्दस्य अर्थः कः? कः अर्थः प्रतीयते पंकजः इति यदा श्रूयते? कमलं, कमलं। किन्तु अन्यत्रापि पुष्पविशेषे पंकजशब्दस्य प्रयोगः सम्भवति वा न वा? अन्यत्र पुष्पविशेषे पंकात् जायते इति खलु पंकजम्। एवं कमलं यथा अस्ति तद्वत् कुमुदः इत्यपि अस्ति, ज्ञायते खलु कुमुदः इति? कुमुदो नाम पंकजः सूर्य
रश्मि संबंधे सति विकसति। कुमुदम् यदस्ति तत् चंद्ररश्मि संबंधे सति तत् विकसति। अस्माकम् अत्र प्रायः रामटेक प्रदेशे बहुत्र कुमुदानामेव तत्र दर्शनं भवति, पङ्कजानां नास्ति। स्लाइट वैलेट कलर मध्ये भवति, तत् कदाचित् पिंक कलर मध्ये भवति, किन्तु कमलं भिन्नं कुमुदं भिन्नं। उभयोः उत्पत्ति प्रदेशस्तु समः। एकस्मिन्नेव तटाके पङ्कजानि अपि भवन्ति, कुमुदानि अपि भवन्ति। तर्हि वस्तुगत्या पङ्काज् जायते इति पङ्कज शब्दस्य उभयत्र प्रयोगार्हता अस्ति। तदपि पङ्कजम् इति भवितुमर्हति। एवं पङ्के यद्यद् जायते तत्र सर्वत्रापि पङ्कजत्वम् अस्ति। किन्तु तत्र अस्माकं तु झटिति पङ्कज शब्द श्रवणे कस्य उपस्थितिर्भवति? कमलस्य उपस्थितिर्भवति। किमर्थम् इत्युक्तौ तत्र न केवला योगशक्तिरस्ति, किन्तु रूढिशक्तिरपि तत्र अस्ति। यत्र एकस्मिन्नेव पदार्थे योगशक्तिः रूढिशक्तिः इति द्विविधापि शक्तिर्भवति, तदा तत्र योगरूढिरस्ति इत्युच्यते। तत् स च शब्दः योगरूढः भवति। स च शब्दः योगरूढः भवति। तत्र रूढिः किमर्थम् अंगीकार्या इत्युक्तौ यदि रूढिः नाङ्गीक्रियते, केवल योगशक्तिरेव कमले अस्ति पङ्कजशब्दस्य इति उच्यते, तत्र द्वेधा तत्र क्लेशाः भवन्ति। एकमस्ति अस्माकम् अनुभवः कथमस्ति? पङ्कजशब्दस्य श्रवणे कमलस्य उपस्थितिर्भवति। केन रूपेण कमलस्य उपस्थितिर्भवति? तत्र शक्यतावच्छेदकं किं पूर्वमपि इदमागतं। शक्यतावच्छेदकं लक्ष्यतावच्छेदकम् इत्यादिकं पूर्वमपि आगतं। तत्र पङ्कज कमलस्य केन रूपेण उपस्थितिः? किं पङ्कजत्वेन रूपेण उपस्थितिः, कमलत्वेन वा उपस्थितिः? कथमस्ति उपस्थितिः? कमलत्वेन। कमलत्वेन उपस्थितिरस्ति। अतः यदि केवलं तत्र योगशक्तिरेव स्वीक्रियते, कमलत्वेन कमलस्य उपस्थितिः पङ्कजपदात् न भवेत्, किन्तु पङ्कजत्वेनैव रूपेण तस्य उपस्थितिर्भवेत् इति एकः क्लेशः। सः अनुभवः तु कथमस्ति? कमलत्वेन रूपेण कमलस्य उपस्थितिरस्ति। एवमेव पङ्कजत्वं यथा कमले अस्ति तद्वत् कुमुदेपि अस्ति इत्यतः कुमुदेपि पङ्कज शब्दस्य स्वार्षकप्रयोगस्य, किन्तु स्वार्षकप्रयोगस्तु कुमुदे नास्ति, कमले एव अस्ति। अयं सर्वमपि अनुभवः अस्ति। एतद् अनुभव अनुरोधेन किं क्रियते? तत्र न केवल यौगिकशक्तिरस्ति, किन्तु रूढिशक्तिरप्यस्ति इत्यङ्गीक्रियते। रूढिशक्तिः कमले केन रूपेण अस्ति? कमलत्वेन रूपेण अस्ति। योगाद् रूढिर्बलीयसी इति कश्चन नियमः अस्ति। योगशक्त्यपेक्षया रूढिशक्तिर्बलीयसी। यदि इदानीम् इदमेव तत्र उदाहरणमपि भवितुमर्हति। पङ्कजशब्दस्य योगः योगशक्तिः यद्यपि कुमुदेपि अस्ति, तथापि कमले एव रूढिशक्तेरपि सत्वात् योगाद् रूढिर्बलीयसी इति न्यायेन पङ्कजशब्दात् केवलं कमलस्यैव उपस्थितिर्भवति, तदपि कमलत्वेन रूपेण। किमर्थं? रूढिशक्तिः कमलत्वेन रूपेण अस्ति, तस्य बलवत्वम् अस्ति इत्यतः योगशक्त्यपेक्षया योगशक्तिरप्यस्ति तत्र सहायकतया। अतः तत्र पङ्कजशब्दात् कमलत्वेनैव रूपेण कमलस्य उपस्थितिर्भवति इति उच्यते। पङ्कजादिपदेषु योगरूढिः, अत्र योगरूढिः इति यदा आगतं तदा योगः नामकः रूढिर्नामकः इति वक्तव्यं खलु उच्यते। अतः अवयवशक्तिर्योगः, समुदायशक्तिः रूढिः। नियतपद्मत्वज्ञानार्थं समुदायशक्तिः। किमर्थं समुदायशक्तिः नाम रूढिशक्तिः अंगीकार्य नियतपद्मत्वज्ञानार्थं पङ्कजशब्दात् नियतरूपेण पद्मत्वेन रूपेण पद्मस्य ज्ञानार्थं समुदायशक्तिः स्वीकार्या। अन्यथा यदि समुदायशक्तिः न स्वीक्रियते तदा कुमुदेपि प्रयोगप्रसङ्गात् पङ्कजशब्दस्य कुमुदे अपि तत्र प्रयोगः स्यात्। इदानीम् अस्यैव व्याख्यानं पठामः। यद्यपि पदं तावत् चतुर्विधं, कीदृशं चतुर्विधं पूर्वमुक्तं? यौगिकं, रूढं, योगरूढं, यौगिकरूढं चेति। यौगिकं, रूढं, योगरूढं,
यौगिकरूढं चेति पदं चतुर्विधं भवति। योगः नामकः अवयवशक्तिः, अवयवशक्तिर्नामकः पूर्वोक्तः। तन्मात्रेण अर्थप्रतिपादकं यौगिकं, नाम अवयवशक्तिमात्रेण अर्थप्रतिपादकः शब्दः अर्थप्रतिपादकं पदं वा यौगिकम् इति उच्यते। यथा पाचकादिपदं पाचकः इति प्रयुज्यते। पाचकशब्दस्य कः अर्थः? पाकं यः करोति सः पाचकः। यो यः पाकं करोति तस्य सर्वस्यापि पाचकशब्देन तत्र प्रयोगः भवति। पाचकशब्देन सर्वदा पाचकः इति यदा उच्यते अस्माकम् अवयवशक्तिः बहु सुलभतया तत्र भवति। पाचकः अन्यत् कार्यं यः करोति तं पाचकः इति अस्माभिः नैव प्रयुज्यते। किमर्थं? सः पाकं न करोति इत्यतः। नाम सर्वदा अस्माकं स्मरणं तत्र अवयवशक्त्या भवति। तत्र कः शब्दः प्रयुक्तः? पाचकः, चालकः, पाचकः एवमस्ति खलु। चालकः पाचकः कुतो न भवति? सः न चालयति। अयं तु पाकं करोति, स तु चालयति यानम्, अतः सः चालकः भवति, अयं पाचकः। अत्र स्फुटं तत्र व्युत्पत्तिः, शब्दस्य व्युत्पत्तिः स्फुटम् अस्ति इत्यतः तत्र अवयवशक्त्या एव तत्र बोधः भवति। पाचकत्वेनैव रूपेण पाचकस्य बोधः, तत्र अन्यरूपेण न भवति। जातं रूढिः समुदायशक्तिः तन्मात्रेण, नाम रूढिशक्तिमात्रेण, योगशक्तिः तत्र न कार्यं करोति। रूढिशक्तिमात्रेण अर्थस्य किञ्चित् अर्थस्य प्रतिपादकं यद् भवति पदं तत् रूढम् इत्युच्यते। यथा गवादिपदं गौः, घटः, कुड्यं, मठः इत्यादिक शब्दाः प्रयुज्यन्ते। तत्र कदापि गौः इति किमर्थं गौः गां गौः इत्युच्यते अस्माभिः? गौः किमर्थं गौः इति शब्देनैव प्रयुज्यते? तस्य व्युत्पत्तिः का इत्युक्तौ अस्माभिः तत्र सर्वत्र किमपि न ज्ञायते। गौः नाम गौः, तादेव सा संज्ञा तथैव गृहीता अस्माभिः। किमर्थम् इति प्रश्नः एव नोदेति। एवं झटिति गोत्वेन रूपेण तत्र गोः तत्र उपस्थितिर्भवति। इदं भवति रूढम्। तृतीयं किमस्ति? योगरूढिभ्यां परस्पर सहकारेण अर्थप्रतिपादकं तृतीयं। यथा पंकजादिपदं योगरूढिभ्यां परस्पर सहकारेण इत्युक्तं। परस्पर सहकारः इत्यस्य कोऽर्थः? योगशक्तिः एकस्मिन् पदार्थे अस्ति, तस्मिन्नेव पदार्थे यदि रूढिशक्तिरस्ति तर्हि अत्र अनयोः परस्परं साहाय्यं नाम। योगशक्तिः यत्र यस्मिन् पदार्थे तस्मिन्नेव पदार्थे रूढिशक्तिरस्ति चेत् तत्र अनयोः विरोधः किमपि नास्ति। योगरूढ्योः विरोधः किमपि नास्ति। किन्तु कुमुदस्य ग्रहणे तु विरोधः अस्ति। योगशक्तिः यदि कुमुदे अस्ति इति स्वीक्रियते तत्र रूढिशक्तिर्नास्ति, तत्र परस्परं विरोधः अस्ति। तत्र ततः अत्र तु किं तत्र विरोधस्तु नास्ति, साहाय्यमस्ति, परस्परं सहकारित्वमस्ति। तादृश अर्थस्य प्रतिपादकं यद् यद् पदं भवति तद्भवति योगरूढं। नाम योगरूढिभ्यां परस्पर अर्थसहकारेण एकार्थबोधकत्वम्, एकार्थवाचकत्वम् इति इतोपि वक्तव्यम्। एकार्थवाचकत्वं यस्य शब्दस्य सः शब्दः योगरूढः। योगरूढं यौगिकरूढम् इति किञ्चित् व्यत्यासेन अस्ति। अतः तत्र किञ्चित् जागरूकतया अस्माभिः तत्र ज्ञातव्यं योगरूढम्। यथा पंकजादिपदं योगशक्त्या च परस्पर सहायेन विभिन्न यथा तृतीयं तावदेव। यथा पंकजादिपदम्, अस्मिन् किमपि तत्र विवरणम् अधिकं न दीयते। योगशक्त्या च परस्पर असहायेन, योगरूढापेक्षया यौगिकरूढम् इतोपि किञ्चित् विरुद्धं पश्यन्तु। योगशक्त्या परस्पर असहकारेण अर्थप्रतिपादकं तृतीयं। विभिन्न अर्थप्रतिपादकम्, एकार्थप्रतिपादकं नास्ति, विभिन्न नाम योगशक्तिः एकत्र अस्ति, रूढशक्तिः अन्यत्र अस्ति। अत्र बहुविरोधः अस्ति। पंकजशब्दस्थले तु योगशक्तिः कुमुदेपि अस्ति, अत्रापि अस्ति, कमलेप्यस्ति इत्यस्ति। किन्तु यौगिकरूढस्थले योगशक्तिः अन्यत्र, तत्र रूढशक्तिर्नास्ति, यत्र रूढशक्तिरस्ति तत्र योगशक्तिर्नास्ति इति स्थितिः। तदा यथा किं योगशक्त्या च परस्पर असहायेन विभिन्नार्थप्रतिपादकं चतुर्थं तत् यौगिकरूढं। यथा उद्भिद पदम्। उद्भिद इति शब्दः अस्ति। उद्भिद्यते इति उद्भिद नाम
उद्भिद्य जायते इति उद्भिद् इति यदा योगशक्तिः स्वीक्रियते कुत्र अस्ति योगशक्तिः तरुगुल्मादिषु योगशक्तिरस्ति एवं खलु तरुगुल्मादीनाम् उत्पत्तिः कथमस्ति आदौ तत्र बीजावापः क्रियते बीजावाप करणोत्तरम् अंकुरः यदा उत्पद्यते तत् कथम् उत्पद्यते भूमिमुत्पाट्य खलु अंकुरः बहिरागच्छति मृदमुत्पाट्य तत् बहिरागच्छति तर्हि तत्र नाम उद्भिद्य तत् उत्पद्यते उद्भिद्य जायते इत्यतः उद्भित् उद्भिद्यते इत्युद्भित् अतः तत्र उद्भिद्य अथवा उद्भिद्यते अनेन भूमिः इत्युद्भित् इत्यपि तत्र उपपादयितुं शक्यते तर्हि उद्भित् शब्दस्य इदानीं यौगिक योगशक्तिः कुत्र अस्ति तरुगुल्मादिषु अस्ति किन्तु उद्भिदा यजेत पशुकामः इति वेदे तत्र किञ्चित् वाक्यमस्ति उद्भिदा यजेत पशुकामः इति पशुकामोद्देश्येन तत्र उद्भिद् यागः विधीयते नाम तत्र यागस्य नामधेयमस्ति नाम अस्ति नामधेयमस्ति उद्भित् इति उद्भिन्नामकः यागः तत्र तेन वाक्येन विधीयते किन्तु तत्र कथम् उद्भित् शब्दस्य तत्र प्रयोगः इत्युक्तौ किञ्चित् उच्यते तत्र यथा वा नाम बलात् तत्र फलं दास्यति इत्यादिकं तत्र किञ्चित् अर्थवर्णनं क्रियते तथापि उद्भित् शब्दस्य प्रयोगस्तु तत्र रूढिशक्त्या एव भवति अस्य यागस्य नाम उद्भित् इति रूढिशक्तिरस्ति समुदायशक्तिः अस्ति अतः तत्र उद्भिदा यजेत इत्युक्तौ तरुगुल्मादिना यजेत इति नार्थः उद्भिन्नामक यागः किं यागं भावयेत् इति अर्थवर्णनं तैः तत्र क्रियते तर्हि तत्र किं जातम् उद्भित् शब्दस्य यागे रूढिशक्तिरस्ति इदानीं पश्यन्तु योगशक्तिः तरुगुल्मादिषु अस्ति रूढिशक्तिः यागे अस्ति पंकजस्थले योगशक्तिः उभयत्र अस्ति कुमुदेप्यस्ति कमलेप्यस्ति रूढिशक्तिस्तु कमले एव अस्ति इति तत्र विशेषः अत्र तु यत्र योगशक्तिः तरुगुल्मादिषु तत्र रूढिशक्तिर्नास्ति यत्र रूढिशक्तिः यागविशेषे तत्र योगशक्तिर्नास्ति इति परस्पर असहायेन योगरूढिभ्यां यद् अर्थद्वयवाचकं भवति विभिन्नार्थप्रतिपादकं भवति तत्पदं युद्भिद् इति पदं विभिन्नार्थ योगशक्त्या तु तरुगुल्मादिवाचकं भवति रूढशक्त्या तु यागवाचकं भवति इत्यतः एतादृश पदं यदस्ति इदं यौगिकरूढं पूर्वोक्तं तावत् योगरूढं भवति इदं यौगिकरूढम् इति उच्यते यथा उद्भित् पदं योगेन तरुगुल्मादेः रूढ्या तु यागविशेषस्य वाचकम् इति पदं यद्यपि चतुर्विधं मूले तावत् पदं चतुर्विधम् इति नोक्तं केवलं पङ्कजादिपदेषु योगरूढिः इति उक्तं किमर्थमिदं सर्वम् आगतम् इति भवति तथापि योगरूढिं प्रदर्श्य तत्र योगरूढ्योः स्वरूपप्रदर्शने तद्रीत्या अन्यत्रापि बोद्धुं शक्यमित्यभिप्रायेण पङ्कजादिपदे योगरूढिं प्रदर्शयति नाम तत्र मूलकारे नाम दीपिकायां तेषां विवक्षा का इत्युक्तौ एतावत्पर्यन्तं योगः शक्तिः लक्षणा गौणी व्यञ्जना इत्यादि विषयेषु निरूपणं कृतं व्यञ्जना तु तत्र अतिरिक्ता नापेक्षते गौणी तावत् लक्षणायाम् अन्तर्भवति लक्षणा त्रिविधा इत्यादिकम् उक्तं शक्ति लक्षण अन्यतर रूपा वृत्तिः इति पदपदार्थयोर्मध्ये सम्बन्धः उक्तः इदानीं नूतनतया रूढिः इति शक्तेरेव पुनः कश्चन विशेषः योगशक्तिः रूढिशक्तिः इति शक्तेः पुनः अवान्तरभेदः प्रदर्शनीयः तद् वक्तव्यं तद् उपपादनीयम् इत्यतः साक्षात् तत्र योगरूढिः इति पङ्कजादिपदं स्वीकृत्य तेन योगस्य रूढेश्च किं समानतया एकदा एव एकप्रयत्नेन एव तेषां निरूपणं भवति इत्याशयेन उक्तं वस्तुगत्या अस्मिन् स्थलविशेषे यदि पदं चतुर्विधम् इत्येवं रूपेण स्वीकृत्य अग्रे गच्छामश्चेत् इतोपि स्फुटप्रतिपत्तिर्भवति तथापि एवं रूपेण किमर्थम् उक्तम् इत्युक्तौ लाघवानुरोधेन तथा उक्तम् इति व्याख्याकारैः ग्रन्थस्य न्यूनतां पूरयन्ति व्याख्याकाराः तत्र ग्रन्थस्य न्यूनतां पूरयन्ति योगरूढ योगसहिता तत्र योगरूढं नाम योगसहिता रूढिः किमर्थं पङ्कजपदं योगरूढं खलु
तर्हि योगरूढिभ्यां परस्पर सहायेन एकार्थबोधकं भवति इति उक्तं खलु। अतः योगसहितारूढिः तत्र योगरूढिः। यदि योग असहितारूढिः तदा यौगिकरूढिः इत्यपि वक्तुं शक्यते अस्माभिः। ननु पंकजादिपदेषु योग एवास्तु तावतैव निर्वाहात् इत्याशङ्क्य। अत्र किमर्थं पंकजशब्दे कमले किमर्थं योगरूढिरङ्गीकार्या? केवलं योगः अस्ति खलु। योगः बाधितश्चेत् रूढिविषये खलु चिन्तनीयम् अस्माभिः। योगस्तु अस्ति पंकजे, तर्हि योगशक्तिः केवला अस्तु पंकजे कमले, किमर्थं रूढिशक्तिरपि तत्र स्वीक्रियते इत्याशङ्क्य पंकजशब्दस्य पद्मत्वावच्छिन्ने वृत्तिमन्तरा नियमेन पद्मत्वावच्छिन्न भानम् अनुभवसिद्धं न निर्वहति। इदमेव उक्तम्। अत एव मया पृष्टं पंकजशब्दात् केन रूपेण कमलस्य उपस्थितिः? कमलत्वेन रूपेण, नाम कमलत्व विशिष्टे शक्तिः इति अस्माभिः तत्र उपपादनीयम्। कमलत्व विशिष्टे शक्तिः इति केवल योगशक्त्या नहीं उपपादयितुं शक्यते। किमर्थं? योगशक्त्या पंकजत्व विशिष्टे एव शक्तिः संभवति, पद्मत्व विशिष्टे शक्तिः नैव संभवति। अतः पद्मत्व विशिष्टे यदि पंकज शब्दस्य शक्तिरस्ति इत्यङ्गीकार्या तदा योगसहिता रूढिः इदस्ति इति स्वीक्रियते चेदेव इदं संभवति। अतः एव प्रकृते योगरूढिः इति अत्र उपपाद्यते। पंकजशब्दस्य पद्मत्वावच्छिन्ने वृत्तिमन्तरा नियमेन पद्मत्वावच्छिन्न भानम् अनुभवसिद्धं यदस्ति तत् न निर्वहति इति पद्मत्वावच्छिन्न भान अनुभवे विप्रतिपन्नं जातम्। अतः तदुक्तम्। इदानीं निर्वहति इति पद्मत्वावच्छिन्न भानानुभवे विप्रतिपन्नं प्रत्याह अन्यथेति। यदि तथा न भवति खलु पद्मत्वावच्छिन्नस्यैव किमर्थं तथा स्वीकर्तव्यम् इति चेत् तथा अन्यथा कुमुदेव प्रसंगात् कुमुदेव प्रयोग प्रसंगात् यदि केवला योगशक्तिः स्वीक्रियते तदा कुमुदे अपि पंकज शब्दस्य प्रयोगः स्यात्, किन्तु पंकज शब्दस्य स्वारसिकः प्रयोगः नाम साधारणतया प्रामाणिकः एवं किं बहुत्र दृश्यमानः प्रयोगस्तु कथमस्ति इत्युक्तौ पंकज शब्दस्य पद्मे एव प्रयोगः दृश्यते न तु कुमुदे इत्यतः कुमुदे तत्र प्रयोगः स्यात् तद्वारणार्थं रूढिशक्तिरपि अपेक्षते इति उच्यते। नियतपद्मत्वावच्छिन्न भानोपयोगि समुदाय शक्ति अनङ्गीकारः इत्यर्थः। तावदेव। अनङ्गीकारे अन्यथा इत्यस्य अर्थवर्णनं क्रियते। नियतपद्मत्वावच्छिन्न भानोपयोगी ये भानोपयोगिनी या समुदाय शक्तिः तादृश समुदाय शक्तेरनङ्गीकारे इत्यर्थः इति। प्रयोगः कस्य पदस्य प्रयोगः? पंकजपदस्य प्रयोगः इत्यर्थः। अतः अत्र एकः विषयः समाप्तः। अग्रे कार्यत्वावच्छिन्ने शक्तिः इति अन्यः एव विषयः, तदा अन्यत्र